तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमो वितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानां यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुर्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारैः स्तुष्येऽखिलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा ग्रहीतुम् वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरो प्रतिमो विबुद्ध्या कल्पान्तकालपवनोद्धतनत्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् सोऽहं तथापि तव भक्तिमशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रम् नाभ्येति किं निजशिशो परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां यत्कोकिलः किल मधौ मधुरं विरौति तच्चाम्रचारुकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्ततिसन्निबद्धम् पापं क्षणात्क्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारम् मत्वेति नाथ तव संस्तमनं मयेद मारभ्यते तनुधियापि तव प्रभावा चेतो हरिष्यति सतां नलिनीदलेषु मुक्ताफलद्युतिमुपैति ननोदबिन्दो आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी नाट्यद्भुतं भुवनघोषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्त तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र दोषमुपयाति जनस्य चक्षु पीत्वापयः शशिकरद्युतिदुग्धसिन्धो क्षारं जलं जलनिधे त्रसितुं क इच्छेत् येषान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते। सोऽप्यनवपृथिव्या। यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्व ते सुरनरोरगनेत्रहारी। निःशेषनिर्जितजगत्त्रितयोपमानम्। बिम्बं कलङ्कमलिनं क्व निशाकरस्य। यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाङ्ककलाकलाप। शुभ्रा पुनास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रितास्त्रिजगदीश्वरनाथमेकम्। कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभे। नीतं मनादपि मनो न विकारमार्दम्। कल्पान्तकालमरुताचलिताचलेन। किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूर। कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां। दीपोपरस्त्वमसि नाथ जगत्प्रकाश। नास्तं कदाचिदुपयासि न राहुगम्य। पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्भोधरोदरनिरुद्धमहाप्रभाव। सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारम्। दम्यं न राहुवदनस्य न वारिदानां। विभ्राजते तव मुखाब्जमनल्पकान्तिम्। विद्योतयज्जगदपूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिनान्निविवस्वता वा। युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ। निष्पन्नशालिवनशालिनि जीवलोके। कार्यं कियज्जलधरैर्जलभारनम्रै। ज्ञानं यथा त्वयि विभाति कृतावकाशम्। नैवं तथा हरिहरादिषु नायकेषु। तेजस्फुरन्मणिषु याति यथा महत्त्वम्। नैवं तु काचशकले किरणाकुलेऽपि। मन्नैवरं हरिहरादय एव दृष्टा। दृष्टेषु येषु हृदयं त्वयि तोष्यमेति। किं वीक्षितेन भवता भुवि येन नान्य। कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रान्। नान्या सुतं त्वदुपमं जननी प्रसूता। सर्वादिशो दधति भानि सहस्ररश्मिं। प्राच्यैव दिग्जनयति स्फुरदंशुजालं। त्वामामनन्ति मुनयः परमं पुमांस। मादित्यवर्णममलं तमसः परस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युम्। नान्यः शिव शिवपदस्य मुनीन्द्रपन्था। त्वामव्ययं विभुमचिन्तमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीरशिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषैः त्वं संश्रितो निरवकाशतया मुनीश दोषैरुपात्तविविधाश्रयजातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैरशोकतरुसंश्रितमुन्मयूख मा भातिरूपममलं भवतो नितान्तम् स्पष्टोल्लसत्किरणमस्ततमो वितानम् बिम्बं रवेरिव पयोधरपार्श्ववर्ती सिंहासने मणिमयूखशिखामि चित्रे विभ्राजते तव वपुः कलकावदातम् बिम्बं वियद्विलसदंशुलतावितानम् तुङ्गोदयात्रिशिरसीव सहस्ररश्मे कुन्दावदातचलचामरचारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम् उद्यच्छशाङ्कशुचिनिर्झरवारिधार मुच्चैस्तटं सुरगिरेरिव शातकौम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगितभानुकरप्रतापम् मुक्ताबलप्रकरजालविवृद्धशोभम् प्रख्यापयत्रिजगतः परमेश्वरत्वम् गम्भीरताररवपूरितदिग्विभाग त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराजजयभूषणघोषकः सन् खेदुन्दुभिर्ध्वलति ते यशसः प्रबादी मन्दारसुन्दरनमेरुसुपारिजात सन्तानकादिकुसुमोत्करवृष्टिरुद्घा गन्धोदबिन्दुशुभमन्दमरुत्रपाता दिव्यादिवः पतति ते मचसान्ततेर्वा शुम्भत्प्रभावलयगौरिविभाविभोस्ते लोकत्रयी द्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्या जयत्यपि निशामपि सोमसौम्याम् स्वर्गापवर्गगममार्गविमार्गणेष्ट सद्धर्मतत्त्वकथनैकपटुस्त्रिलोक्या दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभावपरिणामगुणैः प्रयुक्ता। पूज्य। उन्निद्रहेमनवपङ्कजपुञ्जकान्ति पर्युल्लसन्नखमयूखशिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्रधत्त पद्मानि तत्र विबुधा परिकल्पयन्ति। इत्थं यथा तव विभूतिरभुज्जिनेन्द्र धर्मोपदेशनविधौ न तथा परस्य। यादृक्प्रभादिनकृतः प्रतान्धकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि। ज्योतन्मदाविनविलोलकपोलमूल मत्तभ्रमद्भ्रमरनादविवृद्धकोपम् ऐरावताभमिभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानां। भिन्नैभकुम्भगलदुज्ज्वलशोणिताक्त मुक्ताफलप्रकरभूषितभूमिभाग बद्धक्रमक्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंश्रितं ते। कल्पान्तकालपवनोद्धतवह्नितल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं विश्वं जिघत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयत्यशेषम्। रक्तिक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्क त्वन्नामनावदमनि हृदयस्य पुंसः। वल्लत्तुरङ्गगजगर्णितभीमनाद माजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापबीब्धं त्वत्कीर्तनात्म इवाशुभिदामुपैति। कुन्ताग्रभिन्नगजशोणितवारिवाह मेधावतारतरणातुरयोध भीमे युद्धे जयं विजितदुर्जयजेयपक्षा त्वत्पादपङ्कजवनाश्रयिणो लभन्ते। अम्भोनिधौ क्षुभितभीषणनक्रचक्र पाठेन पीठभयदोल्बणवाडवाग्नौ रङ्गत्तरङ्गशिखरस्थितयानपात्रा त्रासं विहाय भवतः स्मरणाद्व्रजन्ति। उद्भूतभीषणजलोदरभारभुग्ना शोच्यां दशामुपगताश्च्युतजीविताशा त्वत्पादपङ्कजरजोऽमृतदीग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपा। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगरकोटिनिघृष्टजङ्घा त्वन्नाममन्त्रमनिशं मनुजा स्मरन्त सद्यः स्वयं विगतमन्धभया भवन्ति। मत्तद्विपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थं तस्याशु नाशमुपयाति भयं भियेव। यस्तावकं स्तवमिमं मतिमानधीते स्तोत्रस्रजं तव जिनेन्द्रगुणैर्निबद्धा। भक्ति। नित्यामया विविधवर्णविचित्रपुष्पा धत्ते जनो यैह कण्ठगतामजस्रम् तं मानतुङ्गमवशा समुपैति लक्ष्मी।